व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशभः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। अद्य सूत्रमस्ति एच इघ्रस्वादेशे। अत्र एचः इति षष्ठ्यन्तं पदं वर्तते। आदिश्यते असौ आदेशः अत्र आङ्पूर्वगदिशधातोः कर्मणि घय प्रत्यये सति आदेशेति शब्दः निष्पद्यते। ह्रस्वश्चासौ देशः इति ह्रस्वादेशः इति अत्र वर्तते। यद्यपि ह्रस्व शब्दः विशेष्यं वर्तते, आदेश शब्दः विशेषणं भवति, आदेश ह्रस्वः इति भवितव्यम्। ह्रस्वादेशः इति कथम् इति तावत् कश्चन विचारः भवितुमर्हति। किन्तु अत्र सौत्रत्वात् विशेष्यस्यैव पूर्वनिपातः भवति। अस्मात् हेतु अत्र स्वादेश शब्दः निष्पद्यते। अत्र निर्धारणे सप्तमी वर्तते ह्रस्वादेशे। यद्यपि अत्र आदेशः न तु एकः, बहवः आदेशाः सन्ति, तथापि अत्र एकवचनं किमर्थम् इति प्रश्नः भवति। तस्मिन् विषये उच्यते अत्र सौत्रत्वात् एकवचनम्। अतएव वृत्तौ आदिश्यमानेषु ह्रस्वेषु एचः इगेव स्यात् एवं रूपेण तत्र व्यवहारः वर्तते। एवं कुत्रापि आदिश्यमानेषु ह्रस्वेषु मध्ये इत्यपि पाठः कैश्चित् स्वीक्रियते। तत्र मध्ये इति पाठः अत्र उचितः नास्ति। यतोहि तद्योगे एव षष्ठ्याः औचित्यात्। अयं तत्र कश्चन अपूर्वविधिः नास्ति, किन्तु नियमविधिः वर्तते। अप्राप्तमेव नियम्यते। एवं पूर्वभागसदृशः उत्तरभागस्तु इवर्णो वर्णसदृशः। तत्र पूर्वः सादिश्य सादिशः अवर्णम् अस्ति, तस्य इग्रहणे निवृत्तौ इकार इवर्णसादृश्यमात्रम् आदाय अत्र एकारस्य ऐकारश्च इवर्णः उवर्णः दृश्यात् ओकारस्य उकारस्य उवर्णः इति व्यवस्था न्यायप्राप्ता वर्तते। यथा प्राप्तमेव अत्र नियमनं भवति, अतएव यथा संख्यां न भवति। एवं रूपेण अत्र विचारः अग्रे भविष्यति। अत्र पूर्वम् एतस्य सूत्रस्य प्रयोजनविषये भगवतः भाष्यकारस्य जिज्ञासा भवति, किमर्थम् इदम् उच्यते, एतस्य सूत्रस्य का आवश्यकता वर्तते। तत्र कात्यायनः वार्तिकं प्रस्तौति। एचः इग्वचनं सवर्णाकार निवृत्त्यर्थम्। अत्र एच स्थाने इक
वचनम यद भवति अर्थात इक विधातव्यम ह्रस्वत्वेन एतत् कथनं भवति सवर्णाकार निवृत्त्यर्थम। तो यत्र सवर्णः यः अकारः वर्तते स न भवेत् अत्र एतदर्थम अत्र एतत् सूत्रस्य आवश्यकता वर्तते। भाष्यकारः वार्तिकं व्याख्याति एके इक् भवति इत्युच्यते सवर्ण निवृत्त्यर्थम अकार निवृत्त्यर्थं च। सवर्णस्य निवृत्ते अकारस्य निवृत्तये च एतत् सूत्रं वर्तते। तत्र प्रयोगोऽपि भवति सवर्ण निवृत्त्यर्थं तावत् एङ्गा ह्रस्वादेशासनेषु अर्ध अत्र सवर्ण निवृत्त्यर्थं तावत् एङ्गा ह्रस्वादेशासनेषु अर्ध एकारः अर्धोकारो मामाभूत्। यतोहि अत्र एङ्गः द्विमात्रिकत्वं वर्तते। तर्हि यदा एच ह्रस्वादेशः इत्येव स्यात् तर्हि ह्रस्व इत्यस्य एकमात्रिकत्वेन ग्रहणे सति अर्थ एकारस्य स्थाने ह्रस्व एकार अर्थात एकमात्रिकः एकारः ओ इत्यस्य स्थाने एकमात्रिकः ओकारः ऐ स्थाने एकमात्रिकः ऐकारः औ स्थाने एकमात्रिकः औकारः सावर्ण्यात् न भवेत् एतदर्थम् एतत् सूत्रं वर्तते। एङ्गा ह्रस्वादेशासनेषु अर्ध एकारः अर्धोकारो वा मा भूत्। अकार निवृत्त्यर्थं च इमौ ऐचौ समाहार वर्णौ। समाहार वर्णौ इत्यस्य किं तात्पर्यम्? तत्र मात्रा अवर्णस्य मात्रे इवर्णो वर्णयोः अर्थात अत्र एचः ऐचः अत्र यौ अत्र वर्णौ ऐकार औकारौ तत्र एकमात्रा अवर्णस्य भवति एकमात्रा ऐ इत्यत्र इवर्णस्य औ इत्यत्र उवर्णस्य भवति। अतः एतौ द्वौ अपि वर्णौ तत्र समाहार वर्णौ अत्र यतोहि तत्र वर्णद्वयस्य समाहारः वर्तते। तत्र तयोर्ह्रस्व शासनेषु कदाचित् इवर्णः कदाचित् अवर्णः स्यात् कदाचित् इवर्णो वर्णौ मा कदाचित् अवर्णं भूत् इत्येवमर्थम् इदम् उच्यते इति भाष्यकारः प्रतिपादयति। अर्थात यदा अत्र ह्रस्वः देशः भवति तर्हि कदाचित् अवर्णः प्राप्नोति कदाचित् इवर्णः ऐ इत्यत्र उवर्णः औ इत्यत्र प्राप्नोति तो कदाचित् अवर्णं न भवेत् इवर्णः उवर्णः एव भवेत् एतदर्थम् एतत् सूत्रं तत्र स्वीक्रियते वर्तते। अत्र प्रश्नः भवति एतस्मिन् विषये किञ्चित् प्रदीपकारः अपि वदति। एङ्गः प्रश्लिष्टवर्णत्वात् प्रश्लिष्टौ अर्ध एकार अर्ध ओकारो प्राप्नुतः। तत्र एकारे एकारद्वयम् एकमात्रिकः एकारः एकारद्वयम् इति कृत्वा तत्र मात्रिका तत्र द्विमात्रिकः अयम् एकारः ओकारः वर्तते। तस्य अर्धः एकमात्रिकः एकारः एवं मत्वा अत्र अयं विचारः प्रस्तुतः न तो विश्लिष्टावर्णयोः अचोः इति भावः। समाहार वर्णौ इत्यस्य तात्पर्यं वदति कैयटः समाह्रियमाणावयवत्वात्।
अत्र वर्णानां समाहारः वर्तते। एवं हेतोः अत्र विचारः प्रकटितः। तेनापि भाष्यकारः तत्र पृच्छति किं यत् प्रयोजनम् अत्र एतस्य सूत्रस्य दत्तं वर्तते, किं तत् प्रयोजनम् उचितं वर्तते, अस्ति प्रयोजनम् एतत्, तत्र उत्तरं भवति किं तर्हि, अर्थात् अस्त्येव। पुनः अपि तत्र विचारः भवति दीर्घप्रसङ्गस्तु। अत्र एक अपरमपि प्रयोजनं दीयते। चेत् एतत् सूत्रं न स्यात् तर्हि दीर्घप्रसङ्गोऽपि स्यात्। दीर्घास्त्विकाः प्राप्नुवन्ति किं कारणस्थानेन्तरतमो भवति इति। अर्थात् यदा अत्र एकारस्य स्थाने ह्रस्वः विधीयते तदा आन्तरतम्यात् अत्र दीर्घः ईकारः भवेत्, दीर्घः ऊकारः भवेत्। कथं? यतोहि स्थाने अत्र द्विमात्रिकः, तो तस्य स्थाने यः आदेशः भवेत् सोऽपि द्विमात्रिकः एव स्यात् प्रमाणकृत आन्तर्यात्। तत्स्थानेन्तरतमः इति सूत्रसहायकारणेन तत्र आक्षेपः भवति एव तु न भवितुमर्हति। यतोहि अत्र ह्रस्वादेशे इति वदति। ह्रस्वादेशे तत्र दीर्घ ईकारः दीर्घ उकारः कथं स्यात्? ननु च ह्रस्वादेशे इत्युच्यते तेन दीर्घो न भविष्यति। तत्रोच्यते ह्रस्वादेशे इत्यत्र या सप्तमी, सा सप्तमी अत्र विषय सप्तमी वर्तते। ह्रस्वादेश विषये, ह्रस्वादेश विषये तत्र एवं भवति। अत्र शंका या कृता वर्तते तर्हि ह्रस्वादेश विषये अर्थात ह्रस्वादेश प्रसंगे एवं रूपेण तत्र विचारे तदा तो दीर्घस्य प्राप्ति न भवितुमर्हति। किन्तु यद् विषय सप्तमी भवति अर्थात ह्रस्वदेशस्य यत्र प्रसंगः तत्र इक् भवति, एवं रूपेण एचः ह्रस्व प्रसंगे इक् भवति। यत्र ह्रस्वो विधीयते तत्र एतस्य उपस्थानं स्यात्। तो अत्र किं भवेत्? अत्र इकः विधीयमानः अन्तरतमः दीर्घः एव प्राप्नुवन्ति। ह्रस्वस्य बाधितत्वात् दीर्घेषु कृतेषु पुनः ह्रस्वः न भवितुमर्हति। समाध्येतो अर्थात अपवादत्वेन एतस्य प्रसक्तिः अत्र स्यात्। फलतः तदर्थम् अत्र एच इग्रस्वादेशे सूत्रे अत्र इग्रहणम् आवश्यकं भवति। एतत् सूत्रमपि आवश्यकं भवति। दीर्घा प्रसंगस्तु निवर्तकत्वात् इति अतिरिक्तं वार्तिकं वर्तते। एतस्य समाधानार्थं प्रस्तुतमस्ति। दीर्घाणां तु इकाम् अप्रसंग, अर्थात दीर्घाणाम् इकां विधानम् अत्र न भवितुमर्हति। किं कारणं? निवर्तकत्वात्। अत्र अनेन सूत्रेण अत्र न इकः निवर्त्यन्ते, इकः अत्र निर्वृत्तिर्न भवति। किं तरभिः भवति? अत्र अनिकः निवर्त्यन्ते, अर्थात अत्र अनिकः कश्चन न भवेत्। इकः एव अनिकः विधानं न स्यात् भवेत्, इकः एव विधानं स्यात्। एतदर्थम् एतत् सूत्रं वर्तते। तो सिद्ध्या हि अत्र ह्रस्वा इकश्च अनिकश्च। अत्र एतस्मिन् प्रसंगे ह्रस्वाः इकाः अपि प्राप्ताः भवन्ति। अनिकाः ये सन्ति अकार प्रभृतयः तेषां प्राप्तिर्भवति।
अत्र एतत् सूत्रं यतोहि नियमार्थं भवति। अनिकाः अपि प्राप्तिः वर्तते, अनिकामपि प्राप्तिः वर्तते, इकामपि प्राप्तिर्वर्तते। तत्र इकामे प्रवृत्तिर्भवति, अनिकाः निवर्त्यन्ते। एवं विचारः अत्र भागवता भाष्यकारेण प्रस्तुतम्। अतः दीर्घविषयकः दोषः अत्र न भवितुमर्हति। अग्रे समादधाति सवर्ण निवृत्त्यर्थं यत् एतस्य सूत्रस्य प्रयोजनम् उक्तम् आसीत् पूर्वं तदपि उचितं नास्ति। अतः भाष्यकारः विचारयति सवर्ण निवृत्त्यर्थेन तावन्नार्थः। सवर्ण निवृत्त्यर्थमपि एतस्य सूत्रस्य आवश्यकता नास्ति। कथं? सिद्धमेघः सस्थानत्वात्। सिद्धमेतत् कथम्? एङ्गः सस्थानत्वात्। सस्थानत्वात् इत्यस्य किं तात्पर्यं? समानस्थानत्वात्। एकारस्य तत्र इकार इकारो भविष्यतः, एङ्गः सस्थानत्वात् इकार उकारो भविष्यतः। अर्थात् अत्र समानस्थानकत्वं। यथा एङ्गः अत्र एकारस्य कण्ठतालु स्थानम्, ओकारस्य कण्ठोष्ठस्थानम्, इकारस्यापि तालुस्थानम्, उकारस्यापि ओष्ठस्थानं भवति। अतः अत्र आन्तरतम्यात् इकार उकारयोरेव अत्र विधानं भविष्यति। अर्ध एकारः अर्ध उकारो वा न भविष्यति। कथं न भविष्यति अर्ध एकारः अर्ध उकारो वा? भाष्यकारः एतस्मिन् विषये प्रश्नं वदति। ननु च एङ्गः संस्थानतरौ अर्ध एकार अर्ध ओकारौ। यतोहि एङ्गः समानस्थानकत्वम् अर्ध एकारस्य अर्ध ओकारस्य अधिकं वर्तते। तर्हि संस्थानतरत्वात् अर्ध एकारस्य अर्ध ओकारस्य वा विधानं कथं न भवति? समाधानं भवति भगवतः भाष्यकारस्य न तौ स्तः। यतोहि अर्ध एकारस्य अर्ध ओकारस्य सत्तैव नास्ति। अत्र किं प्रमाणं सत्ता नास्ति? उच्चारणं तु तथा भवितुमर्हत्येव। चेदुच्चारणमेव प्रमाणत्वेन गृह्यते तर्हि अर्ध एकारस्य अर्ध ओकारस्य तत्र उच्चारणं तु भवितुमर्हति। तदा उच्यते यद्भवति तस्यैव उपदेशः भवति। यदि हि तौ स्यातां तौ एव अयम् उपदिशेत्। अर्थात यदि अर्ध एकारस्य अर्ध ओकारस्य अर्ध ऐकारस्य अर्ध औकारस्य सत्ता भवेत् तर्हि चतुर्दश षोडशी एवं ऐ औचित्यत्र तेषामेव उपदेशः भवेत्। एतेषां द्विमात्रिकाणाम् उपदेशः न स्यात्, किन्तु उपदेशस्तु द्विमात्रिकाणां वर्तते। अतः द्विमात्रिकाः एव एकार ओकार ऐकार औकाराः सन्ति। एकमात्रिकाः एकाराः ओकाराः औकाराः ओकाराः औकाराः ऐकाराः एते न सन्ति तत्र। यदि हि तौ स्यातां तौ एव अयम् अयम् अर्थात् आचार्यः उपदिशेत्। अत्र आचार्यत्वेन महेश्वरस्य ग्रहणं। यतोहि महेश्वरकृताः ते उपदेशाः सन्ति। चतुर्दश सूत्राणां ये उपदेश तत्र यः उपदेशः स महेश्वरकृतः। अतः आचार्यपदेन महेश्वरस्य ग्रहणं करणीयम्। अतएव तत्र प्रत्याहारान्निके तत्र कैयटः लिखितवान् अत्र आचार्यपदेन महेश्वरस्य ग्रहणमिति। तत्र प्रश्नः भवति, भवान् कथयति यत् अर्ध एकारः अर्ध ओकारः अर्ध ऐकारः अर्ध औकारः नास्ति, अतएव तेषाम् उपदेशः तथा न वर्तते। किन्तु ते तु सन्त्येव, तेषां वेदे प्रयोगः अपि भवति। कुत्र? तत्र सामवेदे। भाष्यकारः कथयति ननु च भोश्छन्दोगानां सात्यमुग्रिराणायनीया अर्ध एकारम अर्ध ओकारम चाधीयते। अर्थात तो सत्यमुग्राणी राणायनीय
या शाखा वर्तते तस्याः शाखाध्यायिनः ये छन्दोगाः सन्ति अर्थात सामवेदिनः सन्ति ते अर्धम एकारम अर्धम ओकारम अधीयते वदन्ति च। सुजाते अश्वसूनृते अध्वर्यो उद्रिभिः सुतं शुक्रन्ते एन्यत यजतं ते एन्यत एवं रूपेण तत्र पाठः वर्तते। तो अश्व इति उच्चारणम् उद्रिभिः इति उच्चारणम् एन्यत इति उच्चारणम् अत्र एकमात्रिकम् उच्चारणं तत्र तथा भवति। अनेन ज्ञायते यत् ह्रस्व एकारः ह्रस्व ओकारः ह्रस्व ऐकारः ह्रस्व औकारः एतेषामपि सत्ता विद्यत एव, अतएव तत्र वेदे तथा प्रयोगः भवति। भाष्यकारः समाधानाति एवं न पार्षदकृतिरेषा तत्र भवताम्। पार्षदकृति ऐसा इत्यस्य किं तात्पर्यम्? अर्थात केवलं तेषाम् एव परंपरायाम् अपि च तेष्वेव मंत्रेषु तथा प्रयोगः भवति, न तु अन्यत्र तादृशः प्रयोगः प्रसिद्धः न च अन्यस्मिन् वेदे प्रसिद्धः तस्मिन् अपि वेदे तान् मंत्रान् विहाय अन्यत्र न प्रसिद्धः। अतः भाष्यकारः समाददाति पार्षदकृतिरेषा तत्र भवताम् नैव लोके नाप्यन्यस्मिन् वेदे अर्ध एकारः अर्ध ओकारो वा अस्ति। तत्र भवताम् छान्दोगानां पार्षदकृतिरेषा अर्थात केवलं स्वसभायां स्वपरंपरायां तत्रापि तेषाम् एव मंत्राणाम् उच्चारण समये अर्ध एकारः अर्ध ओकारः उच्चार्यते। फलतः तेषाम् अन्यस्मिन् वेदेपि सत्ता नास्ति, तस्मिन् वेदे तान् मंत्रान् विहाय सत्ता नास्ति। फलतः अर्ध एकारः अर्ध ओकारः अनयोः सत्तैव नास्ति इति वक्तुं शक्यते। फलतः एतेषाम् अत्र विधानमपि न स्यात्। भाष्यकारः कथयति एवं अकार निवृत्त्यर्थेन अपि नार्थः। अकार निवृत्त्यर्थम अपि एतत् सूत्रस्य आवश्यकता नास्ति। ऐचोश्चोत्तर भूयस्त्वात्, यतोहि यः ऐच प्रत्याहारान्तर्गतौ यौ वर्णौ वर्तेते ऐकारः औकारः, अत्र किमस्ति? अत्र उत्तरभूयस्त्वं वर्तते। उत्तरभूयस्त्वात् अर्थात् तत्र द्विमात्रिकः अयम् ऐकारवर्णः औकारवर्णः। यदा उत्तरभागे भूयस्त्वं स्यात् तर्हि यः पूर्वभागः अकारः तत्र अर्धमात्रा एव भवति। ईकारस्य उकारस्य च सार्धैकमात्रा भवति। अतः अत्र इकारः उकारः एव स्यात्, अकारः न स्यात् स्वयमेव। ऐचोश्चोत्तर भूयस्त्वात् अवर्णो न भविष्यति। भूयसी मात्रा इवर्णा वर्णयोः अल्पीयसी अवर्णस्य। अल्पीयसी इत्युक्ते अर्धमात्रा वर्तते, भूयसी इत्युक्ते सार्धमात्रा वर्तते। तो अर्धमात्रा अकारस्य सार्धमात्रा ईकारस्य उकारस्य तयोः विधानं स्यात्। भूयसा एव ग्रहणानि भविष्यन्ति, अर्थात् येषां स्वरूपम् अधिकं वर्तते तेषामेव ग्रहणं भवति। तत्र लोकेपि दृश्यते। भाष्यकारः तथा तत्र दर्शयति। तथा तद्यथा ब्राह्मण ग्राम आनीयताम् इत्युच्यते। तो ब्राह्मण ग्राम आनीयताम् इत्युक्ते केवलं यत्र ब्राह्मणाः वसन्ति तस्य ग्रामस्य जनाः तत्र आनीयताम् इति तत्र वक्तुं शक्यते, किन्तु एवं न भवति।
ग्राम इत्युक्ते तत्र चावरतः पंचकारुकी भवति। भाष्यकारः कथयति यत्र पंच शिल्पकारः भवन्ति स एव ग्राम पदेन तत्र उच्यते। ते पंचशिल्पकाराः यत्र कुलालः कर्मारः वर्धकीः नापितः रजकः एते पंचकारुकीत्वेन गृह्यन्ते। यत्र कुलालः भवति कर्मारः भवति वर्धकी भवति नापितः भवति रजकः भवति। तो एतेषामपि परिवारः तत्र भवन्ति। तदा एव ग्राम शब्दत्वेन तेषां। किन्तु यत्र यस्मिन् ग्रामे ब्राह्मणानां बाहुल्यं भवति तत्र ब्राह्मणग्रामः इत्युच्यते। तो बाहुल्यत्वादेव भूयस्त्वादेव ब्राह्मणग्रामत्वेन तस्य ग्रामस्य ग्रहणं भवति। भवन्तु नाम तत्र पंचकारुकः तत्र कारुकः भवन्ति। एवं रूपेण अत्र यः उत्तरभागः इकारस्य उकारस्य तत्र सार्धमात्रायाः सत्त्वात् अत्र तयोरेव ग्रहणं स्यात्। अकारस्य ग्रहणं स्यात्। अकारस्य प्राप्तिरेव नास्ति। अतः एतदपि प्रयोजनं न भवति। अनया रीत्या एतस्य सूत्रस्य प्रत्याख्यानमपि भवति। तेन एतत् सूत्रम् आवश्यकं न भवति। आन्तरतम्यात् केवलं तत्र ईकारः उकारः एव स्यात् स्वयमेव। अतः एतत् सूत्रस्य आवश्यकता नास्ति इति वक्तुं शक्यते। एवमेव तत्र भगवता भाष्यकारिणा व्याख्यातं कात्यायनेनापि तथैव प्रदर्शितम्। तत्र विचारदृष्ट्या यद्यपि एतत् सूत्रस्य आवश्यकता तथा न प्रतीयते, तथापि यथा तत्र अनेकत्र भगवता भाष्यकारेणापि कैयटेनापि नागेशेनापि प्रतिपादितं यत् केवलम् उच्चारणकृतम् एव गौरवं न भवति, विचारकृतमपि गौरवं भवति। विचारकृतस्य गौरवस्य अत्र आधिक्यात् उच्चारणकृत गौरवमेव तत्र लघु प्रतीयते इति कृत्वा एतत् सूत्रस्य प्रत्याख्यानमपि कथञ्चित् तत्र गौरवत्वात् त्यज्यते। एतत् सूत्रं स्वीकृति इति वक्तुं शक्यते। अपरं सूत्रं वर्तते षष्ठी स्थाने योगा। एतत् सूत्रं परिभाषा सूत्रं वर्तते। एतस्यापि विचारः कश्चन आवश्यकः क्रियते च तत्। अत्र एतस्य सूत्रस्य तत्र या वृत्तिः भवति तत्र लिखितमस्ति अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगा बोध्या। यस्याः षष्ठ्याः संबंधः निर्धारितः न वर्तते तत्र स्थाने इति पदस्य संबंधः तत्र भवति। योगः नाम संबंधः। एवं रूपेण अत्र विचारः कश्चन तत्र संजातः वर्तते। षष्ठी इति प्रथमान्तं पदं, स्थाने योगा अत्रापि समस्तं पदं वर्तते। अत्र स्थाने योगः अस्याः स स्थाने योगा अत्र सप्तम्याः अत्र निपातनात् अलुग् वर्तते। एवं रूपेण अत्र समासः भवितुमर्हति। भाष्यकारः अपि तथा विचारयति किमिदं स्थाने योगेति।
समाधानं भवति स्थाने योगः अस्याः स इयं स्थाने योगः सप्तम्यलोपो निपातनात् सप्तम्याः अत्र अलुप् भवति निपातनात् भाष्यकारेण अपरूपी समासः एकः विहितः तृतीयायाः वा एत्वम् अत्र स्थानेन योगः अस्याः एवं रूपेण अत्र समासः भवति निपातनात् अत्र तृतीया स्थाने तत्र एत्वं जायते तेन स्थाने योगः भवति एवं रूपेण अत्र समासद्वयम् आश्रयितुं शक्यते इति भाष्यकारस्य कथनं वर्तते। अत्र स्थानपदम् अत्र यद् वर्तते स्थाने इत्यस्य किं तात्पर्यं किमर्थम् अत्र स्थाने इति पदं दत्तं वर्तते अत्रापि विषये तत्र विचारः भवति। कैयटः तस्मिन् विषये विचारयति सः कथयति स्थानम् अर्थः इति केचिदाहुः तिष्ठन्ति अस्मिन् शब्दः इति स्थानम् तो अर्थे च शब्दः तिष्ठति तेन अस्तेर्भूरित्यर्थः। अत्र स्थान शब्दः अर्थवाची भवति एवं रूपेण तत्र तादृशः व्यवहारः केचन कुर्वन्ति। अग्रे तत्र कैयटः कथयति अन्ये त्वाहुः भ्रजो रोपधयोरमन्यतरस्याम् इत्यादौ रोपधादीनाम् अनर्थक्यात् अर्थात यदा स्थान शब्द अर्थवाची स्यात् तर्हि भ्रजो रोपधयोरमन्यतरस्याम् इत्यत्र रोपधादीनां तत्र अनर्थक्यं स्यात्। अतः अत्र स्थान शब्दः तत्र स्थानार्थे न भवेत् तत्र अर्थार्थकः न स्यात् अपितु प्रसंगवाची वर्तते स्थीयते इति स्थानं स्थागत निवृत्तौ धातुः अत्र भावे लुट् प्रत्ययः वर्तते भाव साधना प्रसंगवाची स्थान शब्दः अत्र आश्रयते तेन अस्तेर्भूत्यत्र अस्तेः प्रसंगे अत्र भू इति प्रयुज्यते एवं रूपेण तत्र विचारः कश्चन कैयटेन दत्तः तथैव विचारः नागेशेनापि विहितः वर्तते। एवं अत्र स्थान विषय विचारः सञ्जातः। पुनः अत्र एतस्य सूत्रस्य प्रयोजन विषये जिज्ञासा भवति किमर्थं पुनरिदम् उच्यते एतस्य सूत्रस्य का आवश्यकता वर्तते किमर्थम् एतत् सूत्रं वर्तते। समाधानं भवति षष्ठ्याः स्थाने योगवचनं नियमार्थम् षष्ठ्याः स्थाने योगवचनं यद् वर्तते तत् नियमार्थं वर्तते नियमार्थो अयम् आरम्भः अत्र नियमार्थं वर्तते 100 षष्ठ्यर्थाः भाष्यकारः कथयति 100 अर्थात शतोत्तर एकोत्तर शतम् इति 100 षष्ठ्यर्थः। तदा प्रश्नः भवति किं षष्ठ्यर्थाः सर्वेपि षष्ठ्यर्थाः भवद्भिः परिगणिताः वा अतएव 100 षष्ठ्यर्थाः इति वदन्ति अत्र उच्यते अतएव अनन्तरम् उच्यते यावन्तो वा ते सन्ति अथवा यावन्तः ते भवन्तु अर्थात 100 अधिकाः अपि षष्ठ्यर्थाः भवितुमर्हन्ति इत्यर्थः। ते सर्वे षष्ठ्याम् उच्चरितायां प्राप्नुवन्ति यत्र कुत्रापि षष्ठ्याः उच्चारणं भवति तो षष्ठ्याम् उच्चारितायां ते सर्वेपि यावन्तः षष्ठ्यार्थाः सन्ति सर्वे प्राप्नुवन्ति तत्र। इष्यते च व्याकरणे या षष्ठी सा स्थान योगैव स्यात् किन्तु अभीष्टं किं वर्तते यद् व्याकरणे या षष्ठी सा स्थान योगैव सा स्थाने नैव तस्य सम्बन्धः भवेत् अन्यत्र न भवेत् तो तत् कथं स्यात् तादृशं स्वरूपं कथं सुरक्षितं स्यात् एतस्मिन् विषये
तत्र किम कश्चन यत्नः करणीयः भवति न तच्चान्तरेण यत्नं न सिद्ध्यति षष्ठ्यास्थाने योगवचनं नियमार्थम् एवमर्थम् इदम् उच्यते। यदा षष्ठी स्थाने योग इति सूत्रं न भवति तदा स्थाने योग तत्र स्थाने योगः तत्र षष्ठ्या भवति एवं रूपेण तत्र नियमनं न स्यात्। नियमार्थम् इदम् सूत्रं वर्तते। प्रश्नः भवति किं नियमार्थमेव एतस्य सूत्रस्य आवश्यकता भवति वा? अस्ति प्रयोजनमेतत्? भाष्यकारः किं तर्हि इति। अर्थात् प्रयोजनमेतत् वर्तते। अग्रे तत्र विचारः भवति अवयवषष्ठादिषु अतिप्रसंगः शासो गोः इति। अत्र विचारः भवति अवयवषष्ठ्यादयस्तु न सिद्ध्यन्ति यतो हि षष्ठ्याः उच्चारणं तु बहु वर्तते। सर्वे सर्वाः याः षष्ठ्यः उच्चरिताः सन्ति किं सर्वेषु स्थानेन योगः भवति? षष्ठी स्थाने योग इति सूत्रं तत्र उपतिष्ठति। तदा तेषु अवयवषष्ठ्याः अपि सन्ति। तो अवयवषष्ठ्यादयः ये सन्ति आदितिपदेन स्वस्वामिभावादीनामपि या अन्ये ये सम्बन्धाः तत्र सम्प्राप्ताः तेषां सम्बन्धानामपि आदिपदेन ग्रहणं स्यात्। तो यत्र अवयवाविभाव रूपाः सम्बन्धाः यत्र सन्ति तत्रापि स्थान इति पदार्थस्य तत्र सम्बन्धः स्यात्। प्रश्नः भवति तत्र को दोषः? तत्र दोषः भवति शास इदं हलोः शास धातोः तत्र इत विधानं भवति अंग परे हलादि विभक्ति परे शासेश्च अन्त्यस्य स्यात् उपधा मात्रस्य च। किन्तु अत्र किं स्यात्? अत्र उदुब्धाय गोहः इति सूत्रात् तत्र उपधायः एतस्य अनुवृत्तिर्भवति तेन शास उपधायाः इत स्यात् इत्यर्थः भवति। उपधायाः इत स्यात् अन्तस्य अलोन्त्यस्य इति सूत्रसहकारेण अत्र अन्तस्यापि स्यात्। तेन उभयत्र न भवेत् केवलम् उपधायाः एव भवेत् एतदर्थम् अत्र कश्चन नियमः करणीयः। शास इदं हलो इति शासेः च अन्तस्य स्यात् उपधा मात्रस्य च उदुब्धाय गोः इति गोहे च अन्त्यस्य स्यात् उपधा मात्रस्य उदुब्धाय गोः इत्यत्रापि तथैव। गोहे तत्र अन्तस्यापि स्यात् गोः इत्यत्र हकारस्य स्यात् उपधा इत्यत्र गोघटकस्य ओकारस्य स्यात्। एवं रूपेण अत्र कश्चन दोषः आपतति। तत्र भाष्यकारः अथ च वार्तिककारः तस्मिन् विषये कथयतः अवयवषष्ठ्यादीनां च अप्राप्ति योगस्य असंदिग्धत्वात्। अर्थात अवयवषष्ठ्यादीनां विषये एतस्य सूत्रस्य षष्ठी स्थाने योग सूत्रस्य प्राप्तिरेव नास्ति। कथं? योगस्य असंदिग्धत्वात्। तत्र यः सम्बन्धः सः निर्धारितः वर्तते। तो संबंध विषये तत्र न काचिन जिज्ञासा न च कश्चन संदेहः। तो नियमः कुत्र भवति? सति संदेहे नियमः। यदा कुत्रापि संदेहः भवति तदा तत्र नियमः क्रियते। न च अवयवषष्ठ्यादि संदेहः अवयवषष्ठ्यादयः यत्र भवन्ति तत्र संदेहः एव नास्ति। स्वयमेव तत्र अवयवादिषु अर्थेषु तेषां षष्ठ्या विधानं स्वयमेव भवति। तदा प्रश्नः भवति किं वक्तव्यमेतत्? एतत् करणीयम् षष्ठ्यादीनां चाप्राप्तिर्योगस्यासिन्धकत्वादि आदि वचनम् अत्र करणीयं वा? किं वक्तव्यमेतत्? नहि, अर्थात् न वक्तव्यम्। कथम् अनुच्यमानं गंस्यते? यदा वक्तव्यम् एतद् वचनं न स्यात् तर्हि अनुक्तस्य वचनस्य अत्र विचारः कथं स्यात्? भाष्यकारः कथयति
लोके प्रसिद्धस्य विषयस्य विचारणाय शास्त्रवचनस्य आवश्यकता न भवति। लोकेनैव निर्णयः क्रियते स्वयमेव। शास्त्रस्य आवश्यकता कुत्र भवति? यत्र लोकेन तस्य विषयस्य निर्णयः न भवितुमर्हति, तदा शास्त्रेण तत्र नियमः क्रियते। लौकिकोऽयं दृष्टान्तः तद् यथा लोके कश्चित् कञ्चित् पृच्छति ग्रामान्तरं गमिष्यामि पन्थानं मे भवान् उपदिशतु इति, स तस्मै आचष्टे अमुष्मिन् अवकाशे हस्तदक्षिणः गृहीतव्यः, अमुष्मिन् अवकाशे हस्तवामः इति, यस्तत्र तिर्यक्पथो भवति न तस्मिन् सन्देहः इति कृत्वा नासौ उपदिश्यते। एवं इहापि संदेहे नियमः न च अवयवषष्ठ्यादिषु संदेहः। अर्थात यथा कश्चन तत्र गच्छति कस्मिंश्चित् ग्रामे, तर्हि तत्रत्यं कमपि जनं पृच्छति यत् अमुकस्य गृहे गन्तव्यं वर्तते या ग्रामान्तरं तत्र गमिष्यामि, मार्गं मे भवान् कथयतु, पन्थानं मे भवान् उपदिशतु इति। सः मार्गज्ञः जनः तस्मै कथयति अमुस्मिन् अवकाशे हस्तदक्षिणः गृहीतव्यः। यदा भवान् अग्रे गमिष्यति तदा यस्मिन् तत्र स्थले तत्र चतुष्पथः प्राप्तः भवति, तदा अमुष्मिन् अवकाशे हस्तदक्षिणः गृहीतव्यः, अर्थात् दक्षिणतः तत्र गमनीयम्। अमुष्मिन् अवकाशे हस्तवाम इति, अमुष्मिन् अवकाशे अर्थात् तत्रापि कुत्रापि चतुष्पथादिकं स्यात्, पथद्वयं वा स्यात्, पथत्रयं वा स्यात्, तर्हि हस्तवामः, वामहस्तेन गन्तव्यम्। यस्तत्र तिर्यक्पथो भवति, पथः यः भवति तस्मिन् विषये सन्देहः नास्ति। अमेव पन्थाः अग्रे गमिष्यति कृत्वा तस्मिन् विषये न किञ्चिदपि उपदिश्यते। एवं इहापि संदेहे नियमः यत्र अवयवा विभाव रूपाः षष्ठ्यर्थाः सन्ति तत्र कः सम्बन्धः एवं विषयिणी न काचित् जिज्ञासा भवति तस्मिन् विषये। किन्तु यत्र एतादृशी स्थितिर्नास्ति, कश्चन सम्बन्धः तत्र निर्धारितः न वर्तते, निर्धारितः एव सम्बन्धः वर्तते, तस्मिन् विषये एतस्य सूत्रस्य प्रवृत्तिः षष्ठे स्थाने एतस्य भवत्येव। अतएव सूत्रे वृत्तिः लिखिता वर्तते अनिर्धारित संबंध विशेषा षष्ठी स्थाने योगा बोध्य। एवं रूपेण तत्र समाधानं दत्तम्। अग्रेपि अथवेत्यादिना भगवान् भाष्यकारः अन्यत् प्रयोजनं प्रस्तौति। स्थाने अयोगा स्थाने योगा, एवं रूपेण षष्ठी स्थाने योगा तत् स्थाने योगा इत्यस्य व्याख्यानं तत्र भिन्न रीत्या क्रियते। स्थाने अयोगा इति स्थाने योगा। प्रश्नः भवति किमिदम् अयोग इति? अयोग इति पदस्य किं तात्पर्यं वर्तते? तदा उच्यते अव्यक्त योग अयोगा। योगः नाम संबंधः, यस्य संबंधः अव्यक्तः वर्तते, निर्धारितः नास्ति, स्पष्टः नास्ति, तत्र स्थाने पदस्य तत्र तात्पर्यं गृह्यते। एवं रूपेण समाधानम् अत्र जातम्। तृतीयं समाधानं तत्र प्रस्तौति अथवा योगवती योगा। एवं रूपेण तत्र विहितम्। प्रश्नः भवति का पुनः योगवती? योगवती का वर्तते? उच्यते यस्याः बहवः योगाः सा योगवती। एवं रूपेण योगवती इति शब्दस्य तात्पर्यम्। अत्र मतु प्रत्ययः कथं स्यात्?
केवलं योगा एव स्यात् तत्रुच्यते भूम्निः मतुः भवति। भूम्यर्थे अत्र मतुः प्रत्यय भूम्नि अर्थे, तो भूम्नि अर्थे मतुः प्रत्ययस्य सत्वात् अत्र कश्चन दोषः न भवति। सः अर्थः तत्र स्वयमेव लभ्यते। एवं रूपेण तत्र समाधानं विहितम्। अत्र कश्चन आक्षेपः भवति। विशिष्टा वा षष्ठीय स्थाने योगा अथवा किंचित लिंगम आसज्य वक्ष्यामि इत्थं लिंगा षष्ठीय स्थाने योगा भवति न च तल्लिंग लिंगम अवयव षष्ठादिषु करिष्यते। अथवा तत्र यत् किंचित लिंगम आसज्य किंचित लिंगम चिह्नादिकं तत्र आसज्य वक्ष्यामः इत्थं लिंगा षष्ठी अर्थात् एवं भूता या षष्ठी तत्र स्थाने योगाभूत तत्र भवति तद्भिन्नाः ये षष्ठ्याः सन्ति तत्र तथा विचारः न भवति। न च तल्लिंगम अवयव षष्ठादिषु करिष्यते। तो अवयव षष्ठादिषु तादृशं लिंगकरणं न भवितुमर्हति। एवं रूपेण तत्र समाधानं विहितम्। अनन्तरम् अपरः आक्षेपः वर्तते यद्येवं शास इदं घरोः शाहौ शासिग्रहणं कर्तव्यं स्थाने योगार्थं लिंगम आसक्ष्यामि। अर्थात् यदा शास इदं घरोः शाहौ इत्यादि सूत्राणां यत् कर्तव्यं वर्तते यत् स्थाने योगार्थं लिंगम आसक्ष्यामि। स्थाने योगार्थं तत्र लिंगस्य ज्ञानं करणीयम् इति प्रश्नः। समाधानं भवति न कर्तव्यं तत्र लिंगकरणस्य आवश्यकता एव नास्ति। तर्हि कथं तत्र समाधानं स्यात्? भाष्यकारः वदति यदेव अधः पुरस्तात् अवयवषष्ठ्यर्थं प्रकृतम् एतदुत्तरत्रानुवृत्तं सस्थानियोगार्थं भविष्यति। उच्यते यदेवं शासितं घरोः शाहौ अत्र शासिग्रहणं कर्तव्यं स्थानयोगार्थं लिंगम आसक्ष्यामि इति यत् कथनं वर्तते तस्य कथं स्वरूपं स्यात्? उच्यते न कर्तव्यं यदेवादः पुरस्तात् अवयवषष्ठ्यर्थं प्रकृतम्। अत्र प्रकृतम् अवयवषष्ठ्यर्थं वर्तते। एतदुत्तरत्र अनुवृत्तं सत् स्थानयोगार्थं भविष्यति। तो एतद् उत्तरत्रानुवृत्तं सत् अत्र उत्तरत्र अर्थात अन्यस्मिन् सूत्रे अनुवृत्तं सत् स्थानयोगार्थं भविष्यति अर्थात अनुवृत्त्यर्थं तस्य संबंधः वर्तते। कथम्? अधिकारोणां त्रिप्रकारः। अधिकारस्य तत्र त्रयः प्रकारः भवन्ति। एतस्य भूयसी चर्चा तत्र परिभाषेन्दुशेखरेपि तत्र विदुषा नागेशेन विहिता वर्तते। अत्रापि सैव चर्चा। अधिकारोणां त्रिप्रकारः। कश्चित् एकदेशस्थः सर्वं शास्त्रम् अभिज्वलयति यथा प्रदीपः सुप्रज्वलितः सर्वं वेश्म अभिज्वलयति। तत्र एकः एवं भूतः अधिकारः यः एकदेशस्थः एकस्मिन् स्थले स्थितः सर्वं शास्त्रम् अभिज्वलयति। सर्वं शास्त्रम् अभिज्वलयति नाम सर्वेषां तत्र सर्वेषां तेषां शास्त्राणां तत्र पारंपरिकं तत्र विचारान् प्रकटयति या प्रस्तौति। तो शास्त्रम् अभिज्वलयति यथा प्रदीपः सुप्रज्वलितः सर्वं वेश्माभिज्वलयति। यथा प्रदीपः सुप्रज्वलितः तत्र सम्यक्तया यदा प्रज्वलितः भवति सर्वं वेश्म तथा सम्पूर्णमपि गृहम् अभिज्वलयति प्रकाशयति इत्यर्थः। यदा एकः एव एवं भूतम् इति अधिकारसूत्रं वर्तते। एकस्मिन् स्थितं सत्
तदंतर्गतानि यानि सूत्राणि तेषां समेषां संस्कारं करोति। उदाहरणमपि दत्तं वर्तते। यथा प्रदीपः सुप्रज्वलितः सर्वं वेश्म अभिजलयति। यथा प्रदीपः सुप्रज्वलितः सर्वं वेश्म अभिजलयति एवमेव शास्त्रमपि एकदेशस्थः सन् तत्र सर्वं शास्त्रं यानि शास्त्राणि तस्य अंतर्गतानि भवन्ति। शास्त्र अत्र पदेन सूत्राणां ग्रहणम् अत्र वर्तते। सर्वेषां बोधं विदधाति एवं रूपेण तादृशः विचारः प्राप्यते। अपरः अधिकारः वर्तते यथा रज्ज्वा अयसा वा बद्धं काष्ठम् अनुकृष्यते तद् वचनम् अनुकृष्यते चकारेण। यथा रज्ज्वा अयसा, अयसा इत्यस्य किं तात्पर्यम्? अयसा इत्यस्य तात्पर्यं वर्तते अयसा वा बद्धम्। अयसात्र लौह निर्मित शृंखलेन तत्र योगम तस्य अनिर्देशार्थ इति, अर्थात तस्य निर्देशः यत्र न भवति। यदा हि यदे वादः पुरस्तावयवषष्ठ्यर्थम् एतदुत्तरत्रानुवृत्तं सतस्थाने योगार्थं भविष्यति। तो तद अत्र एषः पक्षः वर्तते त्रिषु अधिकारेषु। अधिकारः प्रतियोगं तस्य अनिर्देशार्थः। तो अधिकारः प्रतियोगम् उपतिष्ठेत् तस्य अनिर्देशार्थः। यतोहि तत्र तस्य अधिकारगतार्थस्य तस्य निर्देशः तस्मिन् सूत्रे परिभाषादिसूत्रे नास्ति, सह संबंधः भवति इति कृत्वा प्रतियोगं तस्य अनिर्देशात्। प्रतियोगम् अर्थात् प्रत्येकं तस्य संस्कारं सः तत्र शास्त्रं करोति। एवं तत्र तृतीयात् अधिकारः प्रतियोगं तस्य अनिर्देशार्थः इति। यदा तदा हि यदेवादः पुरस्तात् अवयवषष्ठ्यर्थं पुरस्तात्। तो एतदुत्तरत्र अनुवृत्तं स्थाने योगार्थं भविष्यति। एतान् सर्वान् विहाय यत्र दोषः वर्तते तान् विहाय अन्यत्र एतदुत्तरत्र अनुवृत्तं सत् स्थानयोगार्थं भविष्यति। स्थानयोगस्य तत्र प्रत्येकं स्थाने उपनिष्ठता तादृशं तस्य तत्र अधिकारत्वं तत्र भवति। अत्र भाष्यकारः कथयति, पूर्वम् अत्र अधिकार पदेन कस्य कस्य ग्रहणं भवति। भाष्यकारः एतस्मिन् विषये न किम् उक्तवान्, किन्तु कैयटः कथयति अत्र अयम् अधिकारः सर्वत्र तु अधिकारत्वेन सर्वत्र तिष्ठति, किन्तु क्वचित् परिभाषा रूपम् अपि भवति। यथा अत्रैव लिखितवान् कश्चिदिति परिभाषा रूपः अत्र इत्यर्थः। एवं रूपेण अत्र विचारः कृतः वर्तते। तो संप्रत्ययमात्रम् एतद् भवति, न हि अनुच्चार्य शब्दं लिंगम शक्यम आसंक्तुम्। अर्थात संप्रत्ययमात्रम् एतद् भवति, अर्थात सर्वस्य ज्ञानस्य तस्य आवश्यकता भवति। न हि अनुच्चार्य शब्दं लिंगम शक्यम आसंक्तुम्, अर्थात केवलम् आचार्यस्य नामोच्चारणं विधाय शब्दस्य लिंगस्य तत्र आश्रयणं न भवितुम् अर्हति। एतदर्थमेव किं करणीयम्? एवं तर्हि आदेशे तल्लिंगं करिष्यसे तत्प्रकृतिम् आकंस्यति। तो आदेशे विषये तल्लिंग विषयं भूतस्य आदेशस्य तत्र लिंगं स्यात्, चिह्नं स्यात्, येन तस्य विधानं तत्प्रकृतिम् आस्कंस्यति। तत्प्रकृतेः तत्र अपि
तत्र स्वपक्षे निर्धारणं भवितुमर्हति। एवं तर्हि आदेशे तल्लिङ्गं करिष्यते तत्प्रकृतिम् आकाङ्क्षते। चेत् एवं रूपेण तल्लिङ्गं करिष्यते तर्हि प्रकृतिम् आकाङ्क्षते, अर्थात् प्रकृतिमपि लिङ्गकार्यं फलिष्यति। तदा उच्यते एवं न, यदि नियमः क्रियते यत्र एकाषष्ठी अनेकं च विशेष्यं तत्र न सिद्ध्यति। यत्र नियमः क्रियते तत्र षष्ठी यत्र एका वर्तते अनेकं च विशेष्यं वर्तते तच्च न सिद्ध्यति। कथं? यथा तत्र अंगस्य हलः अणः संप्रसारणस्य इति हलपि विशेष्यः। अत्र हल विशेष्यः वर्तते एतेषु स्थलेषु। तो अणपि विशेष्यः संप्रसारण विशेष्यः। यदि कार्यत्रयस्य विषये अत्र विचारः भवति तर्हि अत्र अंगस्य इत्यपि विशेष्यः भवति, हलपि विशेष्यः भवति। नहीं, अंगस्य हलः अंगस्य अणः अंगस्य संप्रसारणं। तो अंगस्य हलः एतस्य उदाहरणं भवति अत्र। तो एवं अत्र अणपि विशेषः संप्रसारणं विशेष्यं। यत्र अण भवति तत्र अण तत्र विशेष्यः भवति, संप्रसारणं तत्र विशेषणं भवति। तो अणपि विशेषः संप्रसारणं विशेष्यः। असति पुनर्नियमे कामचारः एकया षष्ठ्या अनेकं विशेषयितुं तद्यथा। तो असत् पुनर्जन्मे नियमे कामचारः। तो पुनर्नियम विषयेपि अत्र कामचारः अर्थात् स्वेच्छा भवति। एकया षष्ठ्या अनेकं विशेषयितुम्। एकया एव षष्ठ्या तत्र अनेकं विशेषणं भवितुमर्हति। यथा तत्र प्रयोगः देवदत्तस्य पुत्रः पाणिः कम्बलः। अत्र सामान्येन अन्वयः न भवति। देवदत्तस्य पुत्रः इत्यत्र यः सम्बन्धः सः जनकभावसम्बन्धः। देवदत्तस्य पाणिः इत्यत्र पाणिसम्बन्धेन अत्र यः वर्तते तत्र किं स्यात्? अत्र अव्ययभावेन अन्वयः। देवदत्तस्य कम्बलः इत्यत्र स्वस्वामी भाव संबंधेन अन्वयः। अतः एतस्मिन् विषये तत्र एतस्य सूत्रस्य आवश्यकता न भवति। फलतः तदर्थम् एतत् सूत्रम् अत्र अनावश्यकमेव इत्थम् अत्र विचारः सञ्जातः। अग्रेपि एतस्मिन् सूत्रे विचारः भविष्यति। अतः श्वः एतस्मिन् विषये वयं चर्चां कर्ता स्मः। अद्य अत्रे विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।